आयुर्वेदे प्रधानाः सिद्धान्ताः के, अष्टाङ्गानि कानि, आयुर्वेदवाङ्मये प्रसिद्धग्रन्थाः के इत्येवम् एवं प्रकारेण एतान् विषयान् ज्ञातुं वयं प्रयत्नं कुर्मः। आयुर्वेदः इति दोर्भिर्युक्ता चतुर्भिस्फटिकमणिमयीम् अक्षमालां दधानाम् अस्तेनेकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सामे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना। वेदमयीं नादमयीं बिन्दुमयीं परपदोद्यदिन्दुमयीं यन्त्रमयीं तन्त्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीं। सभायै नमः। अहं हि धन्वन्तरिरादिदेवो जरारुजा मृत्युहरोमराणां शल्याङ्गमङ्गैरपरैरुपेतं प्राप्तोऽस्मि गां भूय इहोपदेष्टुम् इति धन्वन्तरेः ध्यानम्। अत्र पश्यन्तु, साधारणतया लोके मनुष्यः एवं चिन्तयति, सुखं मे भूयात् दुःखं मा भूत् इत्येवं प्रकारेण। आनन्दः इति वयं वदामः। तस्य आनन्दस्य निर्वचनं कथं वर्तते, कः आनन्दः भवितुमर्हति इत्यादि प्रश्नाः भवन्ति एव। तेषां प्रश्नानां समाधानम् एवं तैत्तिरीय आरण्यक आधारेण एवं वक्तुं शक्यते। सैषानन्दस्य मीमांसा भवति युवा स्यात् साधु युवाध्यापकः आशिष्टो दृढिष्ठो बलिष्ठः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एको मानुष आनन्दः इति तैत्तिरीय आरण्यके उक्तं वर्तते। तत्र आनन्दस्य मीमांसा एवं क्रियते। नवनवोन्मेष यौवनम् अध्यापक इव सर्वेषाम् अनुसरणीय बुद्धेः वैभवम् आरोग्यं दृढशरीरं मनस्थैर्यम् एते विषयाः यस्मिन् भवति तस्य इयं सर्वा भूमिः द्रव्यसमृद्धा भवति। एषः सम्पूर्णः मनुष्यानन्दः भवति इति तैत्तिरीय मन्त्रकथनेन ज्ञायते। एवं प्रकृतितत्त्वविमर्शकधुरन्धराणां भारतीयानां वैज्ञानिकं धर्मसूत्रम् एवं वर्तते। लोककल्याणार्थं भारतीयवैज्ञानिकैः अनेकानि शास्त्राणि आविष्कृतानि वर्तन्ते। तेषु शास्त्रेषु अत्यन्तं प्रधानम् आरोग्यदायकं शास्त्रम् आयुर्वेदशास्त्रम्। एतादृशानि सर्वाणि शास्त्राणि
देववाण्यां गैर्वाण्यामेव उपलभ्यन्ते। सर्वेषां शास्त्राणामिव आयुर्वेदशास्त्रमपि संस्कृते एव उपलभ्यते। संपूर्णानन्दः आरोग्यादेव सिद्ध्यति। आरोग्यं तु महर्षिप्रोक्तात् आयुर्वेदादेव सिद्ध्यति। आयुर्वेद विज्ञानं संस्कृतादेव सिद्ध्यति। अतः संस्कृतस्य अध्ययनम् अत्यन्तम् आवश्यकम् अस्ति इति। इदानीं तु इतोपि आयुर्वेदग्रन्थाः सर्वेपि संस्कृतभाषायामेव वर्तन्ते। संस्कृतभाषाज्ञानं विना आयुर्वेदस्य मूलतत्त्वं वयं ज्ञातुं न प्रभवामः। यदि ट्रान्स्लेशन्स् सेकेण्डरी सोर्स् रूपेण यदि वयं स्वीकुर्मः चेत् तर्हि तत्र अनुवादकस्य अभिप्रायमेव ज्ञातुं प्रभवामः, किन्तु मूलतत्त्वस्य महर्षीणां हृदयतत्त्वं ज्ञातुं न प्रभवामः। अतः संस्कृतज्ञानेनैव आयुर्वेदः सिद्ध्यति। आयुर्वेदेनैव आरोग्यं सिद्ध्यति। आरोग्येनैव अस्माकं सम्पूर्ण आनन्दः सिद्ध्यति। अतः सम्पूर्ण आनन्दप्राप्त्यर्थम् आरोग्यशास्त्रम् आयुर्वेदम् अवश्यम् अध्येतव्यम् इति ज्ञायते। तत्र इतः पूर्वमुक्तरीत्या भारतीय विद्यासु 14 एवं 18 विद्याः सुप्रसिद्धाः वर्तन्ते। अंगानि वेदाश्चत्वारः, मीमांसा न्यायविस्तरः, धर्मशास्त्रं पुराणं तु विद्याख्येता 14, आयुर्वेदो धनुर्वेदो गान्धर्वश्चेति ते त्रयः, अर्थशास्त्रं तु विज्ञेयं विद्याह्यष्टदशैव तु। इत्येवं प्रकारेण येषु आसु 18 विद्यासु आयुर्वेदः अन्यतमः। अत्र अयम् आयुर्वेदः यथा पुनः पूर्वं धनुर्वेदविषये यः विषयः उक्तः, धनुर्वेदः कस्य वेदस्य उपवेदः इति प्रश्नः यदा अभवत्, तदैव आयुर्वेदः आयुर्वेदविषयेपि मतद्वयं दृश्यते। आयुर्वेदः ऋग्वेदस्य उपवेदः इति चरणव्यूहादिग्रन्थेषु उक्तमस्ति। एवं तत्र आयुर्वेदसंहिताग्रन्थेष्वपि उक्तमस्ति आयुर्वेदः ऋग्वेदस्य उपवेदः इति। एवम् अन्यत् मतम् एवं वर्तते आयुर्वेदः अथर्ववेदस्य उपवेदः इति। तत्र इतोपि संहिताग्रन्थानुसारेण तत्र आयुर्वेदः ऋग्वेदस्य उपवेदत्वेन स्वीकृतं वर्तते। आयुर्वेदशब्दस्य अर्थः इतोपि एवं प्रकारेण पञ्चधा आयुर्वेद शब्दस्य निर्वचनानि द्रष्टुं शक्यते। आयुः अस्मिन् विद्यते इत्यायुर्वेदः। आयुः अस्मिन् विद्यते इति। अत्र आयुः प्रतिपाद्यविषयः आयुर्वेदः इति सिद्ध्यति। अत्र प्रतिपाद्यविषयत्वेन स्वीकृतः। द्वितीयः अस्ति आयुर्विद्यते ज्ञायते अनेनेति आयुर्वेदः। आयुः विद्यते ज्ञायते अनेन इति आयुर्वेदः। अत्र आयुर्वेदेन आयुषः ज्ञानसाधकं शास्त्रम् इत्यर्थः। द्वितीयः वेदयतीति वेदः, आयुः वेदयति इति आयुर्वेदः। वेदयति इति वेदः, आयुः वेदयति इति आयुर्वेदः। अत्र आयुर्वेदः आयुषं बोधयति। तृतीयः। चतुर्थः भवति अनेन आयुर्विन्दति इति आयुर्वेदः। अनेन आयुः विन्दति इति आयुर्वेदः। अत्र आयुर्वेदेन जनाः स्वस्थः स्वास्थ्यमयं दीर्घं च आयुषः लाभाय किं करणीयम् इति बोधयति। इदानीम् आयुषः दीर्घायु वयम् इच्छामः, किन्तु तादृश आयुः सम्पादनार्थाय आयुषः प्राप्तये किं करणीयं, किम् अनुसरणीयम् इत्यादि विषयान् बोधयति इति आयुर्वेदः। आयुर्विद्यते विचार्यते अनेन वा इत्यायुर्वेदः। आयुः कथं वर्धते, आयुषः वर्धनार्थं किं करणीयं, कीदृशः उपायाः अनुसरणीयाः इत्यादि विषयाः अत्र बोध्यन्ते, विचार्यन्ते, चर्च्यन्ते। अतः
एवम् आयुर्विद्यते विचार्यते अनेन वा इत्यायुर्वेदः। अत्र आयुर्वेदेन आयुषम् अधिकृत्य विचार्यमाणं शास्त्रम् इत्यर्थः। एवं प्रकारेण आयुर्वेदशब्दस्य निर्वचनानि सन्ति। अतः आयुषः विचारः अत्र क्रियते। आयुः बोध्यते, आयुः वेद्यते, आयुः वर्धते अनेन। नाम अत्र ये विषयाः उक्ताः तेषां विषयाणाम् आचरणेन अनुसरणेन च अस्माकम् आयुः वर्धते इति ज्ञायते। द्वितीयः विषयः वर्तते आयुर्वेदलक्षणम्। लक्षणं किमस्ति? हिताहितं सुखं दुःखम् आयुस्तस्य हिताहितं मानञ्च तच्च यत्रोक्तम् आयुर्वेदः स उच्यते इति चरकसूत्रम्। सूत्रस्थानं 142 श्लोक। हिताहितं सुखं दुःखम् आयुस्तस्य हिताहितं मानञ्च तच्च यत्रोक्तम् आयुर्वेदः स उच्यते इति। हिताहितरूपः सुखदुःखरूपः च भवति आयुः। तस्य आयुषः हिताहितम् आयुर्मानञ्च यस्मिन् शास्त्रे उपदिश्यते तदेव आयुर्वेदशास्त्र संज्ञया चरकसंहितायाम् उक्तम्। अतः आयुर्वेदलक्षणम् आयुर्वेदे किमुच्यते, आयुर्वेदस्य लक्षणं किमिति आशङ्कायाम् एवं समाधानम् उच्यते। हिताहितरूपः सुखदुःखरूपात्मकः भवति आयुः। तस्य आयुषः हिताहितम् आयुर्मानं यस्मिन् शास्त्रे उपदिश्यते तदेव शास्त्रं भवति आयुर्वेदशास्त्रम् इति आयुर्वेदस्य लक्षणं चरकसंहितायाम् उक्तं वर्तते। इदानीं प्रत्येकं शास्त्रस्य अधिकारी सम्बन्धः प्रयोजनम् एवं विषयः इति अनुबन्धचतुष्टयम् उच्यते। तत्र इतोपि प्रयोजनमनुद्दिश्य नमन्दोऽपि प्रवर्तते इति वर्तते खलु। अतः प्रयोजनम् एकं शास्त्रम् एकस्य शास्त्रस्य अध्ययनं कुर्मः इति विषये तत्र प्रयोजनं किमपि भवत्येव। प्रयोजनम् उद्दिश्य एव इदानीम् आयुर्वेदस्य अध्ययनेन अस्माकं कानिचन प्रयोजनानि सिद्ध्यन्ति। अतः किं तत् प्रयोजनं? प्रयोजनं ज्ञात्वा यदि कार्यं क्रियते चेत् तर्हि अस्माकं उत्साहः इतोपि वर्धते एव। अतः आयुर्वेदस्य प्रयोजनम् अपि उक्तमस्ति चरके। सुखार्थाः सर्वभूतानां मताः सर्वा प्रवृत्तयः सुखञ्च न विना धर्मात् तस्मात् धर्मपरो भव इति चरके उक्तमस्ति। सुखार्थाः सर्वभूतानां मताः सर्वा प्रवृत्तयः सुखञ्च न विना धर्मात् तस्मात् धर्मपरो भव। सुखमित्युक्ते किम्? इतः पूर्वम् आनन्दः इत्युक्ते आरोग्यमेव आनन्दम्। अत्र सुखमित्युक्ते व्याधिराहित्यमेव सुखमिति उच्यते। यदि वयं सुखं सुखमिति वदामः किन्तु आयुर्वेदशास्त्रे व्याधिराहित्यमेव सुखम्, व्याधिः दुःखम्, व्याधिः एव दुःखम्। यदि व्याधिः आरोग्यं सम्यक् नास्ति चेत् तत्र उक्तमस्ति खलु शरीरमाद्यं खलु धर्मसाधनं। धर्माचरणविषयेपि यतोहि मनुष्यस्य तत्र पुरुषार्थाः ये सन्ति धर्मार्थकाममोक्षाः, तत्र तेषां पुरुषार्थानाम् आचरणाय तत्र अस्माकं शरीरम् आवश्यकं भवति। शरीरं नास्ति चेत् किमपि कर्तुं न शक्नुमः, आरोग्यं नास्ति चेत् किमपि कर्तुं न शक्नुमः। अतः शरीरमाद्यं खलु धर्मसाधनम् इत्युक्तं तत्र कालिदासेन तत्र कुमारसम्भवे। एवं व्याधिराहित्यं सुखं, व्याधिः सुखं, व्याधिः दुःखम् इति। तत्र पुनः चरकसंहितायाम् एवम् उक्तमस्ति। आयुर्वेदस्य प्रयोजनं प्रधानतया प्रयोजनद्वयं भवति। एकं प्रयोजनं भवति स्वास्थ्यस्य स्वस्थसंरक्षणं, स्वास्थ्यसंरक्षणं। यः स्वस्थः आरोग्यवान् भवति तस्य स्वास्थ्यस्य संरक्षणं कथं करणीयम् इति एकं प्रयोजनं। द्वितीयं भवति आतुरः। यदि रोगः आगतः आतुरस्य विकारप्रशमनं। तत्र यदि रोगिणः रोगस्य प्रशमनं,
इति प्रयोजनद्वयम् उल्लिखितं वर्तते चरकसंहितायां। स्वास्थानां स्वस्थवृत्तावबोधेन व्याधिपीडितानां चिकित्सादिना प्रयोजनकारको भवति आयुर्वेदः। तदेव सूत्रे उक्तमस्ति, प्रयोजनञ्चास्य स्वस्थस्य स्वास्थ्यसंरक्षणम् आतुरस्य रोगविकारप्रशमनम्। विकारः इत्युक्ते दुःखं, विकारः इत्युक्ते रोगः, रोगस्य प्रशमनम्, आतुरः इत्युक्ते रोगी इति। अतः स्वस्थस्य स्वास्थ्यसंरक्षणम्, आतुरः रोगिणः रोगस्य प्रशमनम् इति प्रयोजनद्वयम् अत्र उल्लिखितं वर्तते चरकसंहितायाम्। एवम् आयुर्वेदस्य प्रयोजनद्वयम् अत्र उच्यते। स्वस्थः कः भवति? स्वस्थः इति वदामः। अस्मिन् जगति कः आरोग्यवान्, कः स्वस्थः भवति इत्युक्ते तत्र स्वस्थस्य लक्षणम् अत्र उक्तमस्ति सुश्रुतसंहितायां सूत्रस्थाने 15 47तमे श्लोके। समदोषः समाग्निश्च समधातुमलक्रियः प्रसन्नात्मेन्द्रियमनाः स्वस्थ इत्यभिधीयते। समदोषः समाग्निश्च समधातुमलक्रियः प्रसन्नात्मेन्द्रियमनाः स्वस्थ इत्यभिधीयते। दोषः यतोहि अत्र आयुर्वेदसिद्धान्तेषु त्रिदोषसिद्धान्तः इति अन्यतमः। तत्र 3 दोषाः भवन्ति, वात पित्त कफ इति। एतानेव वयं गुणाः इति, 3 गुणाः इति अपि उच्यते। तत्र गुणसंज्ञापि विद्यते एतेषां। तत्र एते यदा समाः भवन्ति, समानाः भवन्ति, तत्र ते गुणाः भवन्ति। एतेषां यतोहि वातपित्तकफेषु भेदः व्यत्यासः दृश्यते, तत्र ते दोषाः भवन्ति। अतः वातदोषः, इदानीं दोष इति शब्दप्रयोगः विद्यते अत्र। अतः वात पित्त कफ इति 3 दोषाः सन्ति। एतेषां दोषानां समत्वं, समस्थितिः, एतेषु दोषेषु समस्थितिः, यतोहि समदोषः। समाग्निश्च, समाः अग्नयः यस्य सः समाग्निः। इदानीम् अस्माकं शरीरे जठराग्निः भवति, जठरे अग्निः भवति एव। तेने तत्र एतेषाम् अस्माभिः भुज्यमान आहारं सर्वमपि तेनैव अग्निना तत्र सर्वं पच्यते। अतः यस्य शरीरे जठराग्निः, एवं अत्र अग्निः समाग्निश्च, अग्नयः इति अग्नयः, अत्र अग्निः इति जठराग्निः एका एव, किन्तु तत्र आयुर्वेदे 13 अग्नयः उक्ताः। 13 अग्नयः, एकः तत्र जठराग्निः, एवं पञ्चभूताग्नयः, पृथ्वी तेजो वायुराकाश अग्नयः, पञ्चभूतात् अग्नयः 5, 7 धात्वग्नयः, रस रक्त मांस इत्यादि 7 धातवः अस्माकं शरीरे भवन्ति। अतः 7 धात्वग्नयः 7, एवं 7, 5, 12 एवं जठराग्नि आहत्य 13 अग्नयः भवन्ति। इति 13 अग्नयः समाः भवन्ति, सः जनः समाग्निः इत्युच्यते। यतोहि समाग्निः द्वितीयः। समधातुमलक्रियः, समधातु, धातः इदानीम् उक्ताः खलु 7 धातवः। धातु विषये धातवः समाः, एवं मलाः मलक्रियाः, धातवः मलक्रियाः, धातुमलक्रियाः इति। अतः अत्र रस रक्त मांस मेदः मज्जा अस्थि शुक्र, एते 7 धातवः। एतेषां धातूनाम् अपि च मल इत्युक्ते मूत्र पुरीषादि मलानाम् एवम् उत्सर्जनक धातुक्रियाः
मलक्रियाः समाः भवन्ति सः जनः समधातुमलक्रियः भवति। यस्मिन् शरीरे एवं धातवः मल धातूनां क्रियाः मलानां क्रियाः समाः यत्र भवन्ति सः जनः समधातुमलक्रियः भवति। तृतीयः प्रसन्नात्मेन्द्रियमनाः आत्मा एवं इंद्रियाणि आत्मा इंद्रियाणि एवं मनः त्रयः सन्ति अत्र आत्मा इंद्रियाणि मनः आत्मेन्द्रियमनांसि प्रसन्नानि आत्मेन्द्रियमनांसि यस्य सः प्रसन्नात्मेन्द्रियमनाः यः जनः प्रसन्नः भवति यस्य जनस्य इन्द्रियाणि प्रसन्नानि भवन्ति एवं इन्द्रियशब्देन कर्मेन्द्रियाणि ज्ञानेन्द्रियाणि स्वीक्रियन्ते तत्र मनः प्रसन्नं भवति सः जनः प्रसन्नात्मेन्द्रियमनाः इति उच्यते। एवं प्रकारेण एतादृशजनः एव स्वस्थः इति उच्यते कथ्यते। अतः समदोषः समाग्निः च समधातुमलक्रियः प्रसन्नात्मेन्द्रियमनाः स्वस्थः स्वस्थ इत्यभिधीयते। स्वस्थः इत्युच्यते। इत्येवं प्रकारेण स्वस्थस्य लक्षणम् उक्तं सुश्रुतसंहितायाम्। एवं आयुर्वेदग्रन्थः आयुर्वेदः शाश्वतः इति उच्यते चरकसंहितायाम्। अनादित्वात् स्वभावसंसिद्धलक्षणत्वात् भावस्वभावनित्यत्वात् आयुर्वेदः शाश्वतः इति निरूपितवान् चरकः। सोऽयम् आयुर्वेदः शाश्वतो निर्दिश्यते अनादित्वात् स्वभावसंसिद्धलक्षणत्वात् भावस्वभावनित्यत्वाच्च। एवं अनादिः कुत्र इतोपि ईश्वरात् एतत् ज्ञानं सर्वं सम्पन्नमिति आयुर्वेदपरम्परायां वयम् अग्रे पश्यामः। तत्र एवं आयुर्वेदः अनादिः एवं शाश्वतः इति अनादित्वात् शाश्वतः अयम् आयुर्वेदः। एवं स्वभावसंसिद्धलक्षणत्वात् एवं अत्र प्रकृत्यां तत्र उत्पन्नाः औषधयः मूलिका तत्र इत्यादीनाम् आधारेणेव अयं प्रवर्तते। अतः एतादृशैः कारणैः आयुर्वेदः शाश्वतः भवति इति चरकसंहितायां सूत्रस्थाने उक्तमस्ति। एवं आयुर्वेद ऋषि परंपरा कुतः आगतः तत्र विभिन्न ग्रन्थेषु आयुर्वेद ऋषि परंपरा कथमस्ति इत्यादि विषयान् ज्ञातुं प्रयत्नं कुर्मः। आदौ चरकोक्त आयुर्वेद उपदेशकाणां परंपरा एवं संहिता ग्रन्थेषु तत्र किञ्चित् तत्र भेदः दृश्यते। तत्र वयं पश्यामः। आदौ चरकोक्त आयुर्वेदोपदेशकाणां परंपरा ब्रह्मणा हि यथा प्रोक्तम् आयुर्वेदं प्रजापतिः जग्राह निखिलेनादौ अश्विनौ तु पुनस्ततः अश्विभ्यां भगवान् शक्रः प्रतिपेदेह केवलं ऋषि प्रोक्तो भरद्वाजः तस्मात् शक्रमुपागमत् अथ मैत्री परः पुण्यम् आयुर्वेदं पुनर्वसुः शिष्येभ्यो दत्तवान् षड्भ्यः सर्वभूतानुकम्पया अग्निवेशश्च भेलश्च जतूकर्णः पराशरः हारीत क्षारपाणिश्च जगृहुस्तन्मुनेर्वचः इति चरकसंहितायां सूत्रस्थाने आयुर्वेद ऋषि परंपरा एवं प्रोक्ता वर्तते। एतेषां सर्वेषामपि अग्रे चार्ट् कृतमस्ति कस्मात् कः तत्र आयुर्वेदं प्राप्तवान् इति एतेषां श्लोकानां भावम् अग्रे वयं पश्यामः। एवं सुश्रुतोक्त आयुर्वेद उपदेशकानां परंपरा एवं विद्यते। ब्रह्मा प्रोवाच ततः प्रजापतिरधिजगे तस्मादश्विनौ अश्विभ्याम् इन्द्रः इंद्रादहं धन्वन्तरिः मया त्विह प्रदेयमर्थिभ्यः प्रजाहितहेतोः इति सुश्रुतसंहितायां उक्तमस्ति। आदौ तु ब्रह्मा
ब्रह्मा प्रोवाच ततः प्रजापतिरधिजगे ब्रह्मणः प्रजापतिः प्रजापतेः अश्विनौ अश्विभ्याम् इन्द्रः इन्द्रात् धन्वन्तरिः धन्वन्तरी सर्वेषां शिष्याणां तत्र प्रजाहितहेतोः उपदिष्टवान् इत्येवं प्रकारेण सुश्रुतसंहितायाम् आयुर्वेद ऋषिपरम्परा प्रोक्ता वर्तते। नेक्स्ट वाग्भटोक्त आयुर्वेद परंपरा कथं वर्तते इति पश्यामः। ब्रह्मा स्मृत्वा आयुषो वेदं प्रति प्रजापतिमजिग्रहत् सोऽश्विनौ तौ सहस्राक्षं सोत्रिपुत्रादिकान् मुनीन् तेऽग्निवेशादिकांस्ते तु पृथक् तन्त्राणि तेनिरे इति अष्टाङ्गहृदय सूत्रस्थानं। ब्रह्मा ब्रह्मतः प्रजापतिः प्रजापतिः अश्विनौ अश्विभ्यां सहस्राक्षः इन्द्रः इन्द्रात् अत्रिः अत्रिपुत्र एवं प्रकारेण अग्निवेशः इत्यादि शिष्य परंपरा एवं वर्तते। तत्र वाग्भटमतानुसारं आयुर्वेद ऋषि परंपरा एवं विशेषतया अग्निपुराणे गरुडपुराणेपि आयुर्वेद विषयाः उक्ताः सन्ति। एवं ब्रह्मवैवर्तपुराणेपि केचन विषयाः आयुर्वेद परंपरा उक्ता वर्तते। तत्र ब्रह्मवैवर्तपुराणानुसारं धन्वन्तरिः दिवोदासः काशीराजा अश्विनीकुमारौ नकुलः सहदेवः च्यवनः जनकः बुधः जाबालः जाजलिः पैलः करतः अगस्त्यः एते षोडश अत्र परंपरा न उक्ता। एते जनाः एते षोडश महापुरुषाः आयुर्वेद द्रष्टारः सन्ति। एतैः महापुरुषैः षोडश ग्रन्थाः विरचिताः सन्ति इति तत्र ब्रह्मवैवर्तपुराणे षोडशतमे अध्याये एवं प्रकारेण उक्तमस्ति। वेद वेदांग तत्त्वज्ञाः समस्त रोगनाशकाः धन्वन्तरिर्दिवोदासः काशीराजोश्विनौ सुतौ नकुलः सहदेवोर्की च्यवनो जनको बुधः जाबालिः जाजलिः पैलः करतोगस्त्य एव च एते वेदांग वेदज्ञाः षोडश व्याधिनाशकाः इत्येवं प्रकारेण अत्र एतैः विरचिताः ग्रन्थाः एवं प्रकारेण वर्तन्ते। चिकित्सा तत्त्वविज्ञानं धन्वन्तरिः, चिकित्सा दर्पणं दिवोदासः, चिकित्सा कौमुदी काशीराजः एवं अत्र श्लोकाः। अनन्तरं चिकित्सासारः अश्विनीकुमारौ, वैद्यकसर्वस्वं नकुलः, व्याधुसिन्धुमर्दनं सहदेवः, ज्ञानार्णवतन्त्रं यमः, जीवदानं च्यवनः, वैद्यसन्देहभञ्जनं जनकः, सर्वसारः बुधः, तन्त्रसारः जाबालिः एवं वेदांगसारः जाजलिः, निदानं पैलः, सर्वधरतन्त्रं करथः, द्वैततन्त्रं अगस्त्यः इत्येवं प्रकारेण तत्र एते षोडश महापुरुषाः सर्वरोगनाशकाः वेद वेदांग तत्त्वज्ञाः एते महापुरुषाः सन्ति। एतैः षोडश ग्रन्थाः विरचिताः सन्ति, किन्तु एतेषां ग्रन्थानाम् उपलब्धिः इदानीं न दृश्यते। अत्र एते श्लोकाः सन्ति। तन्त्रं वैद्यकसर्वस्तं नकुलस्तु चकार सहदेवश्च व्याधुसिन्धुविमर्दनम् इत्येवं प्रकारेण तत्र श्लोकाः सन्ति। एवं इतः पूर्वम् उक्तमतानुसारं चरक सुश्रुत वाग्भट एवं ब्रह्मवैवर्तपुराणानुसारं तत्र एतेषु ग्रन्थेषु आयुर्वेद ऋषि परंपरा कथं प्रोक्ता इति चरकमतानुसारम् इतः पूर्वम् उक्तरीत्या ब्रह्मा दक्ष प्रजापतिः अश्विनौ इन्द्रः भरद्वाजः पुनर्वसुः आत्रेयः अग्निवेशः बेलः जदूकर्णः पराशर प्रभृतयः एवं चरकमतानुसारम् आयुर्वेद परंपरा। सुश्रुतमतानुसारं ब्रह्मणः दक्ष प्रजापतिः अश्विनौ इन्द्रः धन्वन्तरिः दिवोदासः जौपधेनवः जौरभ्रः। काश्यप संहिता इति अन्यः कश्चन ग्रन्थः वर्तते। तत्र कौमारभृत्या अंगे प्रसिद्धः सः ग्रन्थः। तत्र तस्य ग्रन्थानुसारम् एवम् अस्ति ऋषिपरम्परा। ब्रह्मा अश्विनौ इन्द्रः कश्यपः वसिष्ठः अत्रि भृगु प्रभृतयः। वाग्भटमतानुसारं ब्रह्मा दक्ष प्रजापतिः अश्विनौ इन्द्रः पुनर्वसुः आत्रेयः भरद्वाजः प्रभृतयः। भावमिश्रः कुत्रापि भावमिश्रमतानुसारम् एवं वर्तते। ब्रह्मा
दक्ष प्रजापतिः अश्विनौ आत्रेयः भरद्वाजः धन्वन्तरिः अग्निवेशः भेलः पराशरः क्षारपाणिः इत्येवम् ब्रह्मवैवर्तपुरानुसारं प्रजापतिः भास्करः धन्वन्तर्यादयः एवं प्रकारेण एतेषु ग्रन्थेषु आयुर्वेद ऋषिपरम्परा दृश्यते। एतेषां ग्रन्थानाम् अवलोकनेन आयुर्वेद ऋषिपरम्परा कथं वर्तते इति ज्ञातुं प्रभवामः। एवम् आयुर्वेद ऋषिपरम्परा इत्येकः विषयः समाप्तः। द्वितीयः अस्ति आयुर्वेद मौलिकसिद्धान्ताः मूलभूताः सिद्धान्ताः केषां सिद्धान्तानाम् आधारेण अयं ग्रन्थः अयं विषयः प्रवर्तते इत्यादि प्रश्नाः अवश्यं भवन्ति। तेषां प्रश्नानां समाधानानि एवं तत्र आयुर्वेदग्रन्थेषु उक्तानि सन्ति। अदत्तु सिद्धान्तः समसिद्धान्तराद्धान्तः इति अमरकोशे उक्तमस्ति। सिद्धान्तराद्धान्तः इत्यादि शब्दाः। सिद्धान्तो नाम कः? तपि सिद्धान्तो नाम सः यः परीक्षकैः बहुविधं परीक्ष्य हेतुभिश्च साधयित्वा स्थाप्यते निर्णयः। सः चतुर्विधः: सर्वतन्त्रसिद्धान्तः, प्रतितन्त्रसिद्धान्तः, अधिकरणसिद्धान्तः, अभ्युपगम्यसिद्धान्तश्चेति इति। अतः एवं सिद्धान्तः नाम परीक्षकैः बहुविधं परीक्ष्य हेतुभिश्च साधयित्वा स्थाप्यते निर्णयः। यः निर्णयः स्थाप्यते सः सिद्धान्त इति शब्देन व्यवह्रियते, सः सिद्धान्तः भवति। आयुर्वेदे प्रधानतया अयं सिद्धान्तः चतुर्विधः भवन्ति। एकः सर्वतन्त्रसिद्धान्तः, प्रतितन्त्रसिद्धान्तः, अधिकरणसिद्धान्तः, अभ्युपगमसिद्धान्तः इति। एवम् आदौ तु यः सिद्धान्तः सर्वस्मिन् तन्त्रे आयुर्वेदस्य सर्वेषु अङ्गेषु समानरूपेण प्रसिद्धः भवति, सः सर्वतन्त्रसिद्धान्तः। एकैकं सिद्धान्तं ज्ञातुं प्रयत्नं कुर्मः। सर्वतन्त्रसिद्धान्तः आदौ सर्वस्मिन् तन्त्रे आयुर्वेदस्य सर्वेषु अङ्गेषु समानरूपेण प्रसिद्धः भवति, सः सर्वतन्त्रसिद्धान्तः इत्युच्यते। इदानीं रोगाणां कारणानि, व्याधयः, रोगाणां चिकित्सा उपायाः इति त्रिदयः भवन्ति। इदा आदौ तु रोगाः दृश्यन्ते। तदपि रोगदर्शनेन रोगाणां कारणं किं भवितुमर्हति, किं भवति इति रोगकारणानि, रोगाः, एवं रोगाणां चिकित्सोपायाः भवन्ति। तत्र एवं प्रकारेण एते विषयाः सर्वत्र समानाः भवन्ति। एषः सिद्धान्तः सर्वतन्त्रसिद्धान्तः इति। प्रतितन्त्रसिद्धान्तः द्वितीयः। यः सिद्धान्तः विभिन्नेषु तन्त्रेषु भिन्नभिन्नरूपेण तस्य तन्त्रस्य स्वरूपानुगुणं परीक्ष्य निर्णीतः स्थापितः भवति, सः प्रतितन्त्रसिद्धान्तः। इदानीम् एकः विषयः भवति, किन्तु एकमेव विषयं तत्र भिन्नभिन्नव्यक्तयः भिन्नभिन्नकोणेषु दर्शयन्ति। तत्र अस्ति खलु प्रसिद्धं वाक्यं, तत्र एकः एव विषयः भवति, तत्र एकं विषयं तत्र भिन्नभिन्न द्रष्टारः भिन्नभिन्नकोणेषु दर्शयन्ति। तदेव प्रतितन्त्रसिद्धान्तः इति। भिन्नभिन्नग्रन्थेषु भिन्नभिन्नमतानि दृश्यन्ते। अत्र पश्यन्तु, चरकसंहितायां षड्रसाः प्रसिद्धाः, चरकसंहितायां षड्रसाः निर्दिष्टाः। अन्यत्र आचार्यस्य दामार्गवः इति दामार्गवस्य मतानुसारम् 8 रसाः प्रतिपादिताः वर्तन्ते। एवम् अन्यः विषयः, चरकमतानुसारं 5 ज्ञानेन्द्रियाणि भवन्ति, परन्तु अन्यत्र मनः इति योजयित्रे 6 इन्द्रियाणि इति कथम्? एवं प्रकारेण एकः एव विषयः भिन्नेषु ग्रन्थेषु भिन्न प्रकारेण प्रतिपादितः यः भवति,
तत्र सः सिद्धान्तः प्रतितन्त्रसिद्धान्तः इत्युच्यते। नेक्स्ट् अधिकरणसिद्धान्तः। यः सिद्धान्तः एकं विषयम् अधिकृत्य प्रस्तुतः भवति, परन्तु तस्य सिद्धान्तस्य कारणेन अन्येपि विषयाः स्वयमेव सिद्धाः भवन्ति, तदा सः प्रस्तुतसिद्धान्तः अधिकरणसिद्धान्तः इत्युच्यते। अत्र पश्यन्तु, कर्मबन्धनात् मुक्तः अथवा जीवन्मुक्तः पुरुषः फलस्य इच्छां विना एव स्वकीयस्य कर्तव्यस्य पालनं करोति, यतोहि तस्मिन् कर्मफलस्य इच्छा न भवति इति। अस्य सिद्धान्तनिरूपणेन स्वयमेव सिद्धं यत् कर्मफलं मोक्षः प्रेत्यभावः इति एते विषयाः भवन्ति एव इति। तत्र एवं प्रकारेण एतादृशविषयस्थापनं यद् भवति तत्र अधिकरणसिद्धान्तरूपेण निरूप्यते, निश्चीयते। अभ्युपगमसिद्धान्तः। यद्यपि कोऽपि विषयः असिद्धः अस्ति, अपरीक्षितः अस्ति, उपदिष्टः नास्ति, परं वादकाले वैद्येन स्वीक्रियते, किन्तु कुत्रापि नोल्लिख्यते। इदानीम् अनेकविषयः ज्योतिष्येपि आगच्छति, तत्र कुत्रापि ग्रन्थेषु नोल्लिखितः, न परीक्षितः, न उपदिष्टः, तथापि वैद्यकाले अत्र किञ्चित् दोषः, वैद्येन स्वीक्रियते। यथा द्रव्यं प्रधानं, गुणाः प्रधानाः, वीर्यं प्रधानम् इत्यस्मिन् सन्दर्भे एषः अभ्युपगमसिद्धान्तः। तत्र सन्दर्भानुसारं, तत्र प्रसङ्गानुसारं वैद्येन यः निर्णयः स्वीक्रियते सः निर्णयः तत्र एतादृशनिर्णयः अभ्युपगमसिद्धान्तः इत्युच्यते। एवं प्रकारेण चतुर्विधसिद्धान्ताः सन्ति आयुर्वेदानुसारम्। एवम् आयुर्वेदे प्रमुखाः सिद्धान्ताः एते सन्ति। एतेषां सिद्धान्तानाम् आधारेण आयुर्वेदः प्रवर्तते इति। आदौ तु पाञ्चभौतिकसिद्धान्तः, द्वितीयः भवति त्रिदोषसिद्धान्तः, तृतीयः भवति षड्रससिद्धान्तः, चतुर्थः भवति लोकपुरुषसिद्धान्तः, पंचमः भवति सामान्यविशेषसिद्धान्तः, सिक्स्थ वन भवति गुणसिद्धान्तः। एवं एते प्रधानाः सिद्धान्तः षट्। एवं अन्ये केचन सैद्धान्तिकाः विषयाः अपि सन्ति अस्मिन् आयुर्वेदशास्त्रे। ते च सप्तधातवः, मलाः, द्रव्यं, वीर्यं, विपाकः, प्रभावः, प्रकृतिः, देशः, द्विविधः कालः, रोगारोग्यस्य कारणानि, चिकित्सायां पादचतुष्टयं, निदानादि पञ्चकं, षड् उपक्रमाः। एते सैद्धान्तिकाः विषयाः प्रधान नाम इमेपि प्रधानाः भवन्ति। अतः षट् प्रधानाः सिद्धान्ताः, सैद्धान्तिकविषयाः एवं प्रकारेण त्रयोदश सन्ति। एवं एकैकं विषयं पश्यामः। पाञ्चभौतिकसिद्धान्तः। महाभूतानिकं वायुः, अग्निरापक्षितिस्तथा शब्दस्पर्शश्च रूपञ्च रसो गन्धश्च तद्गुणाः। महाभूतानिकं वायुः आयुर्वेदशास्त्रे पाञ्चभौतिकसिद्धान्तः अत्यन्त प्रधानः भवति। अस्य सिद्धान्तानुसारं जगत्यस्मिन् विद्यमानं सर्वमपि वस्तु पाञ्चभौतिकमेव भवति। तथैव अस्माकं शरीरमपि पञ्चभिः भूतैः पृथिवी अप् तेजो वायुराकाशैः निर्मितं भवति। शरीरस्य पोषणं पाञ्चभौतिकद्रव्यैरेव भवति इति अस्य सिद्धान्तः पाञ्चभौतिकसिद्धान्तः इति आयुर्वेदे प्रधानः सिद्धान्तः भवति। एवं द्वितीयः सिद्धान्तः भवति त्रिदोषसिद्धान्तः। अस्य सिद्धान्तानुसारं वायुः, पित्तं, कफः इति इमे त्रयः दोषाः अस्माकं शरीरस्य रक्षकाः एवं नाशकाः अपि भवन्ति। रक्षकाः यदा भवन्ति तदा त्रयः गुणाः,
नाशकाः यदा भवन्ति तय दोषाः। यदा एते त्रयः दोषाः साम्यवस्थायां भवन्ति तदा शरीरं पोषणं प्राप्य सम्यक् तिष्ठति। यदा एते दोषाः विषमाः भवन्ति तदा शरीरं रोगैः पीडितं सत् नाशनं प्राप्नोति। तदेवोक्तम् अष्टाङ्गसङ्ग्रहे वायुः पित्तं कपश्चेति त्रयो दोषाः समासतः विकृता देहं घ्नन्ति ते वर्तयन्ति च। अष्टाङ्गहृदय संहिता 167। एवं त्रिदोष सिद्धान्तः। तृतीयः भवति षड्रस सिद्धान्तः। षड्रसाः भवन्ति मधुर आम्ललवण कटु कषाय इति एते भवन्ति षड्रसाः। एते रसाः कस्यचित् द्रव्यमाश्रित्यैव भवन्ति। एते रसाः पूर्वपूर्वं नाम अत्र एकः क्रमः दत्तः अस्ति खलु। पूर्वपूर्वं नाम कषायात् कटुः, कटोः तिक्तः, तिक्तात् लवणं, लवणात् अम्लः, अम्लात् मधुरः, बलवत्तरः भवति इति रसास्वाद्वम्ललवण तिक्तोषण कषायकाः षड्द्रव्यमाश्रितास्ते च यथापूर्वं बलावहाः इति षड्रस सिद्धान्तः अयम्। अनन्तरं लोकपुरुष सिद्धान्तः। पुरुषो लोकसंविद इत्युवाच। भगवान् पुनर्वसुरात्रेयः यावन्तो हि लोके मूर्तिमन्तो भावविशेषास्तावन्तः पुरुष यावन्तः पुरुषो तावन्तो लोके इति। अत्र लोकपुरुष सिद्धान्तः इति इदानीं यथा अंडे तथा पिण्डे इति एकं न्यायं वर्तते खलु। इहलोकस्य पृथिव्यादयः यदा भवन्ति तदा मनुष्येऽपि भवन्ति इति अस्य सिद्धान्तस्य विषयः। अतः लोकपुरुष सिद्धान्तः इति। सामान्य विशेष सिद्धान्तः अन्यः। सर्वदा सर्वभावानां सामान्यं वृद्धिकारणं हासो हेतुर्विशेषश्च प्रवृत्तिरुभयस्य तु इति अस्य सिद्धान्तानुसारम् अस्माकं शरीरे ये दोषाः धातवः मलाः अन्ये पांचभौतिकाः भावाश्च भवन्ति ते सर्वेपि आहारद्रव्येषु औषधद्रव्येष्वपि भवन्ति। समानभावयुक्तैः द्रव्यैः शरीरे विद्यमानानां दोषादीनां वृद्धिः तथा विशेषद्रव्यैः शरीरे विद्यमानानां दोषाणां ह्रासः भवति इति सामान्य विशेष सिद्धान्तः। शरीरे केषां दोषा धातुमलादीनां वृद्धेः अथवा क्षयस्य आवश्यकता अस्ति इति विचिन्त्य आहारद्रव्याणां सेवनं करणीयम् इति। अत्र पश्यन्तु, आहारद्रव्येषु औषधद्रव्येषु अपि पांचभौतिकसिद्धान्तः पांचभौतिकविषयाः भवन्ति। अतः केषाम् आहारपदार्थानां सेवनेन के दोषाः वृद्धिं प्राप्नुवन्ति तेषाम् आहार एवं प्रकारेण विचिन्त्य अस्माकं शरीरस्य स्वाभाविकस्थितिम् अनुसृत्य तत्र सेवनं करणीयम् इत्यादि विषयान् वदति अयं च सिद्धान्तः। एवं गुणसिद्धान्तः। गुरुमन्दहिमस्निग्ध श्लेक्ष्णसान्द्रमृदुस्थिराः गुणाः ससूक्ष्मविशदा विंशतिः सविपर्ययाः। अत्र पश्यन्तु, गुरुः, मन्दः, हिमः, स्निग्धः, श्लेक्ष्णः इत्येवं प्रकारेण दशगुणाः, एते दशगुणाः भवन्ति। एवं एतेषामेव दशविपरीतगुणाः अपि भवन्ति। ते च लघुः। अत्र पश्यन्तु, पूर्वक्रमस्य उत्तरक्रमः अपोजिट् रूपेण। गुरुः लघुः, मन्दः तीक्ष्णः, हिमः रूक्षः, स्निग्धः करः, श्लेक्ष्णः द्रवः, सान्द्रः कठिनः, एवं मृदुः चलः। एवं प्रकारेण तत्र 20 गुणाः भवन्ति। एतेषां गुणानाम् आश्रित्य अयं सिद्धान्तः प्रवर्तते। एवं प्रकारेण प्रधानसिद्धान्ताः एते। अन्ये च केचन प्रमुखाः सैद्धान्तिकविषयाः सन्ति खलु। तत्र तेषु सप्तधातवः इति अन्यतमः विषयः। तत्र अस्माकं रसः, रक्तं, मांसः, मेदा, अस्थि, मज्जा, शुक्रम् इति एते सप्तधातवः भवन्ति।
एते धातवः अस्माकं शरीरस्य धारणं कुर्वन्ति। यथा दोषाणां वृद्धेः क्षयात् वा रोगाः भवन्ति, तथा धातूनां वृद्धेः क्षयात् वा रोगाः भवन्ति। यथा दोषाणां वृद्धेः क्षयात् रोगाः सम्भवन्ति, तथैव धातूनां वृद्धेः कारणात् क्षयकारणात् अपि रोगाः भवन्ति। अतः धातूनां साम्यं संरक्षितुं प्रयत्नः करणीयः इति आयुर्वेद तत्र एषः सिद्धान्तः अस्ति। अत्र अन्यः एकः आयुर्वेदे एव उक्तः विषयः एकः वर्तते। सप्तधातवः प्रसिद्धाः। सप्तधातुभिः साकं ओजः इति अष्टमधातुत्वेन प्रतिपादितः वर्तते। अत्र ओजस्तु तेजो धातूनां शुक्रान्तानां परं स्मृतं हृदयस्थमपि व्यापं देहस्थिति निबन्धनम् इति। ओजः धातु शरीरं सर्वं व्याप्य भवति, हृदयगतः अपि भवति प्रधानतया। अतः एवं अंजलिपरिमितं भवति। तत्र ओजः परिणामम् अंजलिपरिमितं भवति इति ओजसः स्वरूपं, तस्य स्वरूपं, निरूपणम् इत्यादि विषयाः तत्र निरूपिताः सन्ति। अतः अष्टमधातुत्वेन ओजो धातु निरूपणमपि कृतम् आयुर्वेदे विशेषतया। मलाः मूत्रशकृत्स्वेदादयोऽपि च। यतोहि साम्यवस्था, स्वस्थशरीरस्य दोषाणां साम्यवस्था आवश्यकी भवति। काले काले मलानां शोधनम् अत्यन्तम् आवश्यकं भवति। आहारद्रव्याणां सेवनात् आरभ्य ओजस्य निर्माणपर्यन्तं निरन्तरं पाकप्रक्रिया प्रचलति अस्माकं शरीरे। तस्य प्रक्रियायाः कारणात् किट्टभागः, प्रसादभागः जायते। प्रसादभागः धातूनां पोषणार्थं भवति। किट्टभागः, मलभागः विभिन्नरूपेण शरीरात् बहिः निर्गच्छति। एवं प्रकारेण मलाः इतोपि मलविसर्जनम् अत्यन्तम् आवश्यकं भवति प्रतिनित्यम्। एवं तत्र पुरीष स्वेदादयः भवन्ति। कर्णमलाः, नासिकमलाः इत्यादि मलाः भवन्ति। वीर्यं द्विविधं भवति। उष्णवीर्यं, शीतवीर्यमिति। उष्णशीतोत्गुणोत्कर्षात् तत्र वीर्यं द्विधा स्मृतम् इति। विपाकः यदा भुक्तानाम् आहारद्रव्याणां पचनक्रिया भवति, तदा विद्यमानानां रसानामपि संयोगः जठराग्निना भवति। आहारद्रव्याणां पचनकाले मधुरादिभिः रसैः साकं जठराग्नेः संयोगः भवति। तेन अन्यः रसविशेषः उत्पद्यते, स एव विपाकः इत्युच्यते। अत्र श्लोकः वर्तते। एवं रस वीर्य विपाकाः कथं वर्तन्ते भवन्तः शृण्वन्ति। अत्र पट्टिकायां रसाः मधुर आम्ल लवण कटुः कषायाः। वीर्यं शीतवीर्यम्, उष्णवीर्यम्, एवं लवणः उष्णवीर्यम्। एवं विपाकः, तत्र विपाकः मधुरः, अम्लः, मधुरः, कटु कटु कटु। एवं प्रकारेण तत्र विपाकः इत्युच्यते। रसवीर्य विपाकाः अत्यन्त प्रधानाः विषयाः भवन्ति। प्रभावः नाम कः इत्युक्ते रसादि साम्ये यत्कर्म विशिष्टं तत् प्रभावजम्। दन्ती रसाद्यैस्तुल्यापि चित्रकस्य विरेचनी, मधुकस्य च मृद्वीका, घृतं क्षीरस्य दीपनम्। अष्टाङ्गृते सूत्रम्। प्रभावः इत्युक्ते कयोश्चित् द्रव्ययोः रसवीर्य विपाकाः समानाः भवन्ति, तथापि एकस्य द्रव्यस्य कार्यं भिन्नं, तथा च अपरस्य कार्यं भिन्नं भवति। तर्हि समानगुणैः युक्तस्य द्रव्यस्य भिन्नं कार्यं प्रभावस्य कारणात् भवति। अत्र पश्यन्तु, चित्रकमिति एकं मूलं, तत्र मधुकं, चित्रकस्य एवं मधुकस्य रसवीर्य विपाकाः समानाः भवन्ति, तथापि दन्ती विरेचनकारी भवति, चित्रकः विरेचकः न भवति।
इतोपि द्रव्यद्वयं भवति तेषु तयोः द्रव्ययोः रसवीर्यविपाकाः यद्यपि समानाः तथापि तत्र भिन्न प्रभावात्मकः भवति इति अत्र निरूपयति अयम् उच्यते प्रभावः इति प्रकृतिः शुक्रसृक् गर्भिणी भोज्य चेष्टा गर्भाशयर्तुषु यस्यात् दोषोऽधिकस्तेन प्रकृतिः सप्ततोदिताः इति अष्टाङ्गहृदये शुक्रासृक् गर्भिणी भोज्य शुक्रम् आर्तवं गर्भिणी गर्भिण्याः आहारः गर्भिण्याः कार्यं गर्भाशयस्य स्वरूपं ऋतुः इति एतैः सप्तभिः कारणैः शिशोः प्रकृतेः निर्माणं भवति। इदानीं शिशोः प्रकृतेः कारणानि एवं प्रकारेण प्रकृतिः इत्युच्यते खलु प्रकृतिः एभिः सप्तभिः कारणैः शिशोः प्रकृतिः निर्मीयते शिशोः प्रकृतेः निर्माणं भवति। अतः एतानि सर्वाणि कारणानि भवन्ति सप्त। देशः भूमिदेह प्रभेदेन देशमाहुरिह द्विधा इति आयुर्वेदे भूदेशः देहदेशः इति द्विविधः भवति। एवं तत्र भूदेशः अत्र विशेषाः भवन्ति किन्तु कालस्य अल्पत्वात् अहं तत् सर्वं न विवृणोमि। अतः भूदेशः देहदेशः इति कालः क्षणादिर्व्याध्यवस्था च कालो भेषजयोगकृत् इति चिकित्सा दृष्ट्या कालः द्विविधः उक्तः। प्रथमः क्षणः काष्ठा कला मुहूर्तः दिनं पक्षः मासः ऋतुः इत्यादि कालः। द्वितीयः भवति व्याधेः अवस्थायाः बोधकः कालः इति। कृपया किं तत्र स्क्रीन् मध्ये किमपि लिखन्ति? एवं प्रकारेण आयुर्वेदे प्रधानाः सिद्धान्ताः तत्र 6 एवं सैद्धान्तिकविषयाः 13 एवं प्रकारेण निरूपिताः सन्ति। एतेषां सिद्धान्तानाम् आधारेणेव आयुर्वेदः प्रवर्तते। एवम् आयुर्वेदशास्त्रे अन्ये च सैद्धान्तिकाः विषयाः एवं प्रकारेण भवन्ति इति। एवं चिकित्सायाः पादचतुष्टयमुक्तमस्ति सर्वत्र। किं तत्र भिषक् द्रव्याण्युपस्थाता रोगी पादचतुष्टयं चिकित्सितस्य निर्दिष्टं प्रत्येकं तच्चतुर्गुणम् इति। वैद्यः औषधं परिचारकः रोगी इति एते चिकित्सायाः 4 पादाः भवन्ति। तेषु प्रत्येकमपि पादस्य 4 गुणाः भवन्ति इति। आहत्य वैद्यः औषधं परिचारकः रोगी इति। अनन्तरं निदानपञ्चकम् इति। निदानं पूर्वरूपाणि रूपाण्युपशयस्तथा सम्प्राप्तिश्चेति विज्ञानं रोगाणां पञ्चथा स्फुर्तम् इति। निदानं त्वादिकारणं रोगस्य कारणं निदानं पञ्चविधं भवति इति। अतः वैद्यः निदानादिभिः 5 प्रकारैः परीक्षणं कृत्वा रोगस्य निर्णयः करणीयः। निदानं पूर्वरूपं रूपम् उपशयः सम्प्राप्तिः इत्येवं प्रकारेण। अनन्तरम् अन्तिमः विषयः सैद्धान्तिकविषयेषु 6 उपक्रमाः। लङ्घनं बृंहणं काले रूक्षणं स्नेहनं तथा स्वेदनं स्तम्भनं चैव जानीते यः स वै भिषक्। लङ्घनं बृंहणं रूक्षणं स्नेहनं स्वेदनं तथा स्तम्भनम् इति एते चिकित्सायाः 6 उपक्रमाः भवन्ति। यः वैद्यः एतेषाम् उपक्रमाणां प्रयोगविधानं सम्यक् ज्ञात्वा करोति सः एव वैद्यः श्रेष्ठः वैद्यः इत्युच्यते। एवं प्रकारेण सैद्धान्तिकविषयाः उक्ताः सन्ति आयुर्वेदग्रन्थेषु। एवं संहिताग्रन्थः इति पूर्वम् उक्तमस्ति। तत्र इदानीम् आयुर्वेदवाङ्मयविषयम् अधिकृत्य किञ्चित् ज्ञातुं प्रयत्नं कुर्मः। अष्टाङ्गानि इह खलु आयुर्वेदो नाम यदुपाङ्गम् अथर्ववेदस्य अनुपात्येव प्रजाः श्लोकशतसहस्रम् अध्यायसहस्रं च कृतवान् स्वयंभूः
तथो अल्पायुष्त्वम् अल्पमेधस्त्वं च आलोक्य नराणां भूयोष्ठदा प्रणीतवान् इति सुश्रुतसंहितायाम् उक्तमस्ति। तत्र पूर्वग्रन्थे श्लोकशतसहस्रं लक्षश्लोकाः अध्यायसहस्रं सहस्र अध्यायाः आसन्। तत्र अल्पायुष्टत्वं कलियुगे अस्माकम् अल्पायुषः अल्पायुः भवति, अल्पमेधस्त्वमपि भवति। तान् नरान् दृष्ट्वा भूयः अष्टधा प्रणीतवान्। अष्टाङ्गानि, अष्टाङ्गेषु एते विषयाः सर्वेपि तत्र ग्रथिताः सन्ति इति। अस्यैव अस्य ग्रन्थस्य नाम ब्रह्मसंहिता इति। किन्तु अयं ग्रन्थः कुत्रापि नोपलभ्यते। अस्य ग्रन्थस्य रचनाकाले एव अष्टाङ्गानि निर्दिष्टानि वर्तन्ते। अष्टाङ्गानि कदा आगतानि, कथम् आगतानि इति निरूपणार्थम् अयम् अंशः, अयं विषयः मूलस्रोतः इति। कानि अष्टाङ्गानि अत्र पश्यन्तु। कृपया कः लिखति भोः? दोषवशात् आगच्छति वा किं तत्र? काय बाल ग्रहोध्वांग शल्यदंष्ट्रा जरावृषान् इति अष्टाङ्गहृदयं। तत् यथा शल्यं शालक्यं कायचिकित्सा भूतविद्या कौमार भृत्य मगधतन्त्रं रसायनतन्त्रं बाजीकरणतन्त्रम् इति सुश्रुतसंहिता। एवं प्रकारेण अष्टाङ्गानि उक्तानि सन्ति। आयुर्वेदे प्रधानतया सम्प्रदायाः त्रयः भवन्ति। कायचिकित्सा सम्प्रदायः, अस्य नाम वर्तते आत्रेयसम्प्रदायः इति। शल्यचिकित्सा सम्प्रदायः वर्तते, अस्य सम्प्रदायस्य नाम धन्वन्तरिसम्प्रदायः इति नाम प्रसिद्धम्। कौमारभृत्यसम्प्रदायः अस्ति काश्यपसम्प्रदायः इति। काश्यपसंहिता इतः पूर्वम् उक्तं खलु। एवं प्रकारेण एते सम्प्रदायाः उच्यन्ते। एवमेव ब्राह्मीसम्प्रदायः इति, ब्रह्ममूलकत्वात् ब्राह्मसम्प्रदायः इति। उपर्युक्त कश्यप धन्वन्तरि आत्रेय संप्रदायाः एते त्रयः ब्राह्मी संप्रदायः इति उच्यते। अत्र विशेषः कः इत्युक्ते अत्र मूलिकाः औषधाः प्रधानाः भवन्ति ब्राह्मी संप्रदाये। द्वितीयः अस्ति शैवी संप्रदायः। अस्य संप्रदायस्य प्रवर्तकौ शिवपार्वत्यौ स्तः। अस्य नाम शैवी संप्रदायः इति। अस्मिन् संप्रदाये रसौषधाः प्रधानाः भवन्ति। अनयोः द्वयोः संप्रदायोः भेदः एवं विद्यते। ब्राह्मी संप्रदाये मूलिकाः औषधाः प्रधानाः भवन्ति, शैवी संप्रदाये रसौषधाः प्रधानाः भवन्ति इति। एवम् आयुर्वेदे यथा साहित्ये बृहत्त्रयी लघुत्रयी इति तत्र प्रसिद्धं वर्तते, तत्र एवमेव सुश्रुतचरक वाग्भट संहिता ग्रन्थाः त्रयः बृहत्त्रयी इति नाम्ना सुप्रसिद्धाः सन्ति। एवं माधवनिदानं भावप्रकाशः शाङ्गधर संहिता इमे त्रयः ग्रन्थाः लघुत्रयी इति नाम्ना तत्र प्रसिद्धाः सन्ति। एवं चरकसंहिता व्याख्यानग्रन्थाः एवं सन्ति। न वदामि, केवलं पश्यन्तु। यतोहि व्याख्यानबाहुल्येनैव ग्रन्थानां तत्र महत्त्वं ज्ञायते। व्याख्यान आधारेणैव ग्रन्थस्य मूलतत्त्वम् अस्मादृशाः ज्ञातुं प्रभवन्ति, नान्यथा। अतः व्याख्यानस्य वैशिष्ट्यं ग्रन्थस्य अध्ययने अत्यधिकं वर्तते इति कथने तत्र नास्ति संशयलेशः। अतः चरकसंहिता व्याख्यानग्रन्थाः एवं 14, सुश्रुतव्याख्यानग्रन्थाः एवं सन्ति। अष्टाङ्गसङ्ग्रहव्याख्याः एवं सन्ति। भट्टारहरिश्चन्द्रः, जिज्जटः, चन्द्रनदनः, रामनाथः, श्रीकृष्णसेनामालिकः, एवं अरुणदत्तः, इन्दुपण्डितः, हेमाद्रिः, एवं आशाधरः, अनेकानि सन्ति। तत्र 18 सन्ति। एवं चरक सुश्रुत वाग्भट संहिता ग्रन्थानां व्याख्याग्रन्थाः एवं प्रकारेण सन्ति। एवं अष्टाङ्गानि,
अष्टाङ्गानि आयुर्वेदे प्रसिद्धानि वर्तन्ते। कायचिकित्सा, बालचिकित्सा, भूतचिकित्सा, शल्यचिकित्सा, शालक्यचिकित्सा, अगधतन्त्रं, रसायनतन्त्रं, वाजीकरणतन्त्रम् इति। कायचिकित्सा नाम सर्वाङ्गसंसृतानां व्याधीनां जरातिसार रक्तपित्त शोषोन्मादापस्मार कुष्ठ मेघादीनाम् उपशमनम्। जनरल मेडिसिन यद् वर्तते कायचिकित्सा। अयं सुश्रुतसंहिता ग्रन्थाधारेण। बालचिकित्सा कौमारभृत्यमिति कथ्यते। कौमारभृत्यं नाम कुमार भरण धात्री क्षीर दोष संशोधनार्थं समुत्थानाञ्च व्याधीनाम् उपशमनार्थम् इति बालचिकित्सा। भूतचिकित्सा इत्युक्ते भूतविद्या नाम देवासुर गन्धर्व यक्ष रक्ष पितृपिशाच ग्रहाद्युपसृष्टचेतसां शान्तिकर्म बलिहरणादि ग्रहोपशमनार्थम् इति। तत्र शल्यं नाम विविध तृण काष्ठ पाषाण पांशु लोह लोष्टास्थि बाल नख पय स्राव दुष्ट व्रण अंतर्गर्भ शल्योद्धरणार्थं यंत्र शस्त्र क्षाराग्नि प्रणिधान व्रण विनिश्चयार्थंच। एवं शल्य चिकित्सा। सत् शालक्य चिकित्सा। शालक्यं नाम ऊर्ध्व जत्रुगतानां रोगानां ENT श्रवण नयन वदन ग्राणादि संस्थितानां व्याधीनाम् उपशमनार्थम्। रसायनतन्त्रं नाम वयस्थापनम् आयुर्मेधाबलकरं रोगापहरण समर्थञ्च। वाजीकरणतन्त्रं नाम अल्प दुष्ट विशुष्क क्षीण रेतसाम् अप्यायन प्रसादोपचय जनन निमित्तं प्रहर्ष जननार्थञ्च। एवं प्रकारेण तत्र अष्टाङ्गानि तत्र निर्दिष्टानि वर्तन्ते संहिता ग्रन्थेषु। तत्र एतेषां विषये अष्टाङ्गानां प्रत्येक ग्रन्थाः अपि सन्ति, किन्तु एते ग्रन्थाः बहवः नोपलभ्यन्ते। केवलं नामान्येव श्रूयन्ते, कानिचन लभ्यन्ते, केचन लभ्यन्ते। अत्र पश्यन्तु अग्निवेश संहिता, जतुकर्ण संहिता, हरिता, खरनादा, अरिद्रा, मार्कंडेय, भानु, भेला, पराशरा, शांगपाणि, विश्वामित्र, अत्रि, भरद्वाज एते कायचिकित्सा प्रधान ग्रन्थाः। कौमारभृत्ये वृद्धकाश्यप संहिता, काश्यप संहिता, जीवकतन्त्रं, पर्वततन्त्रं, बन्धकतन्त्रं, हिरण्याक्षतन्त्रं, रावणतन्त्रम् इति। भूतविद्या अथर्वतन्त्रम्। शालक्यतंत्र प्रधान ग्रंथाः सन्ति। विदेहतंत्रं, कांकायनतंत्रं, गालवतंत्रं, भद्रौषणतंत्रं, चक्षुष्या, शौनक, निमित्ततंत्रं, गार्ग्यतंत्रं, सात्यकीतंत्रं, कराळतंत्रं, कृष्णात्रेयतंत्रं, कात्यायनतंत्रम् इति। अगधतंत्र प्रधान ग्रंथाः सन्ति। वृद्धकाश्यप संहिता, काश्यप संहिता, सनक संहिता, लाट्यायन संहिता, आलम्बायन संहिता, उशनस संहिता, बृहस्पति संहिता इति अगधतंत्र प्रधानाः। एवं शल्यतंत्र प्रधानाः जौषधेनवतंत्रं, जौरभतंत्रं, वृद्धसुश्रुत संहितं, सुश्रुत संहितं, पौष्कलावतंत्रं, वैतरणतंत्रं, वृद्धभोजतंत्रं, भोजतंत्रं, करवीर्यतंत्रं, कृतवीर्यतंत्रं, गोपुररक्षिकतंत्रं, कालुकितंत्रं, कपिलबलतंत्रं, सुभृति गौतमतंत्रम् इति। रसायनतंत्र प्रधानाः, रसायन चिकित्सा प्रधान ग्रंथाः पतंजलतंत्रं, व्याधि, वशिष्ठ, मांडव्य, नागार्जुनतंत्रं, अगस्त्यतंत्रं, भृगुतंत्रं, कपिंजलतंत्रम् एवं। वाजीकरण चिकित्सा प्रधान ग्रंथाः कुचुमारतंत्रम् एवं। एवं प्रकारेण एतान् सर्वान् आधारीकृत्य अष्टांग संग्रहं नाम ग्रन्थम् अरचयत् वाग्भटः। एवं प्रकारेण तत्र आयुर्वेदस्य स्वरूपम्, आयुर्वेद वाङ्मय परिचयं, तत्र आयुर्वेदे प्रधानाः सिद्धान्ताः के इति। एवं प्रकारेण एते प्रधानाः विषयाः भवन्ति। एवमेव तत्र दिनचर्या, ऋतुचर्या, तत्र प्रधान तत्र स्वस्थवृत्ते एते विषयाः सर्वेपि आगच्छन्ति।
एवमेव त्रयः उपस्तम्भाः इति आहारं निद्रा एवम् अब्रह्मचर्यं मैथुनम् एवम् एते त्रयः उपस्तम्भाः इति उच्यते एवमेव तत्र वेगधारणं न करणीयमिति तत्र भोजनविधिः भोजनं कथं भोक्तव्यं तत्र पदार्थविशेषाः द्रव्यविशेषाः इत्यादिविशेषाः तत्र बहवः ग्रन्थाः सन्ति प्रकरणग्रन्थाः अपि आयुर्वेदे अपि प्रकरणग्रन्थाः इति वक्तुं न शक्यते किन्तु एकमपि विषयं प्रधानतया स्वीकृत्य रचिताः ग्रन्थाः उदाहरणार्थं क्षेमकुतूहलं भोजनकुतूहलं चारुचर्या इत्यादि ग्रन्थाः सुप्रसिद्धाः वर्तन्ते एतेषां ग्रन्थानाम् अध्ययनेन अस्माकं इदानीं तत्र वैद्यं वयं न कुर्मः किन्तु अस्माकम् आरोग्यं कथं रक्षितुं शक्यते इत्यादि विषयान् ज्ञातुम् एतेषां ग्रन्थानाम् अध्ययनम् अस्माकमपि आवश्यकं भवति संस्कृतज्ञानमेव आवश्यकं भवति यतोहि संस्कृते तत्र सर्वे ग्रन्थाः संस्कृते एव सन्ति इति कृत्वा तेषां ग्रन्थानाम् अध्ययनेन एवम् आचरणेन अस्माकं यतोहि तत्र ज्योतिर्वैद्यो निरन्तरमिति सद्यः फलति गान्धर्वम् इत्यादि तत्र तानि शास्त्राणि कदा फलन्ति इति तत्र एकः कालः निर्दिष्टः वर्तते किन्तु ज्योतिषशास्त्रस्य वैद्यशास्त्रस्य निरन्तरं तत्र फलति वैद्यशास्त्रम् इति अतः एतादृशस्य वैद्यशास्त्रस्य वैद्यविषयान् स्वास्थ्यविषयान् ज्ञातुम् अवश्यम् आयुर्वेदम् अध्येतव्यम् इति विज्ञाप्य विरमामि। ये केऽपि सन्देहाः जिज्ञासाः अस्ति चेत् प्रष्टुमर्हन्ति यथामति यथाशक्ति प्रयत्नं करिष्ये। अद्भुतः अयं प्रस्तावः अतीव विस्तृतः लघुप्रश्नः तत्र प्रसन्नात्मेन्द्रियमनाः इत्यस्मिन् पदे इन्द्रियाणि तु 10 मनः इति ज्ञातः पदार्थः तत्र आत्मा नाम किम् इति तत्र आत्मा इत्युक्ते स्वा इति तत्र इयं चर्चा इव विस्तृता वर्तते सर प्रसन्नात्मेन्द्रियमनाः इति तत्र आत्मा इत्युक्ते तत्र इतोपि ग्रन्थान्तरेषु उक्ता इति अत्र आत्मा इन्द्रिय मनाः इति कथं वक्तुं शक्यते इत्युक्ते आत्मा स्वामेव स्वम् इति अत्र इत्युक्ते तत्र देहः इति स्वीकर्तव्यः वा आत्मपदेन देहः तदेव किञ्चित् देहम् अन्यत् आत्मा अन्यत् तत्र मतान्तराणि भिन्नानि सन्ति एकम् एवं निश्चित्य वक्तुं न शक्यते इति मन्ये। अस्तु मतभेदाः सन्ति एव यतोहि तत्र भिन्नभिन्नशास्त्रेषु आत्मनः स्वरूपं भिन्नधा उक्तमस्ति खलु अतः आयुर्वेदे तत्र भिन्नमतानि सन्ति इति कृत्वा किञ्चित् आत्मनः मनः विषये द्रव्येषु तत्र महती चर्चा विहिता वर्तते सर्वेषु शास्त्रेषु। अस्तु आचार्य नमस्कार आचार्य। नमस्ते उच्यताम्। संगीत विनियोगे अपि चिकित्सा कुर्वन् शक्नोति इति तत् आयुर्वेदशास्त्रे अस्ति वा? किन्तु आयुर्वेदशास्त्रे मया यावत् दृष्टं तावत्पर्यन्तं तत्र किञ्चित् सङ्गीतेनापि क्रियते इति तत्र उल्लिखितं तत्र श्रुतं मेडं कुत्रापि तत्र प्रत्यक्षतया न दृष्टं किन्तु एतेषु ग्रन्थेषु कुत्रापि नोल्लिखितं मेडं यतोहि सर्वान् ग्रन्थान् मया न अधीतं तथापि यावत् यथामति अहं कुत्रापि नोल्लिखितं मेडं संहिताग्रन्थेषु पूर्णतया न पठितं मयापि किन्तु तत्र यावत् दर्शितं मया तावत् परिमितम्। मया एकः प्रश्नः आटो यूरिन् थेरपी इति नाम्ना इदानीम् एक चिकित्सा पद्धति प्रचलति तदपि आयुर्वेदे अस्ति वा? यूरिन् से ट्रीटमेंट
नो मैडम तत्र अन्या तत्र अत्र न उल्लिखितं मैडम तत्र इतोपि अन्या आयुर्वेदेन इदानीम् अन्याः पद्धतयः याः आगताः तासु पद्धतिषु तत्र उक्तम् इति मन्ये आयुर्वेदे तथा न उक्तम् इतोपि गोमूत्रसेवनम् इत्यादि विषयाः पञ्चगव्यसेवनं पञ्चगव्यैः आरोग्यं कथं सिद्ध्यति इति तत्र पञ्चगव्यविनियोगः उक्तः वर्तते किन्तु एवं प्रकारेण न उक्तं मैडम। धन्यवादः। इतोपि प्रश्नाः सन्ति? नमस्कारः महोदय। नमस्ते। अहं ज्ञातुमिच्छामि भोजनकाले किं किं करणीयं, भोजनं कथम् इति विषये किञ्चित् ज्ञानं ददातु महोदय। यतोहि भोजनसमये तत्र ईर्ष्यादिभावान् तत्र परित्यज्य प्रसन्नभावेन भोजनं करणीयमिति एकः विषयः उक्तः मैडम्। यतोहि भोजनसमये अत्यम्बुपानात् भोजनात् पूर्वं यदि अधिकं जलं पिबति चेत् तर्हि स्थूलकायः आगच्छति इति, भोजनात् परं समनन्तरमेव अधिकं जलं पिबति चेत् तर्हि कार्श्यं शरीरस्य कृशता भवति इति, अतः एव मध्ये मुहुः किञ्चित् किञ्चित् जलं पातव्यं भोजनसमये इति जलपानविधिः उक्तमस्ति। एवमेव भोजनसमये मङ्गलद्रव्याणां, यतोहि 8 मङ्गलानि सन्ति इति, भूमिः तत्र गौर्हुताशनः इत्यादि मङ्गलद्रव्याणां दर्शनं करणीयमिति, प्रसन्न तत्र भावेन तत्र भोजनं करणीयमिति, एवं भोजनपद्धतिः इत्यादि विषयाः तत्र अत्यन्तविस्तृततया उक्ताः सन्ति मैडम स्वस्थवृत्ते। अतः एवं प्रकारेण जलपानविधिः विषये तु पूर्वं किञ्चित् जलं पातव्यं, मध्ये किञ्चित् किञ्चित्, यतोहि पदार्थानां तत्र अन्तः तत्र सुखेन गन्तुं मुहुः पीपेत्। अनन्तरं यतोहि वाग्भटः वदति सार्धैकघण्टा अनन्तरं तत्र यावदावश्यकं तावत् जलं पातव्यम् इति, समनन्तरमेव जलं न पातव्यम् इति वदति वाग्भटः। एवं तत्र भोजनविधिः उक्तमस्ति, भोजनविधिः अत्यन्तविस्तृततया उक्तमस्ति मैडम् तत्र आयुर्वेदे प्रकरणग्रन्थेषु अपि भोजनकुतूहलमिति क्षेमकुतूहलम् इति प्रत्येकग्रन्थाः सन्ति, तत्रापि एते विषयाः सामान्यविषयाः उक्ताः सन्ति। धन्यवादः महोदय, बहु उत्तममस्ति कक्षापि, उत्तमवाक्य सर्व विषयान् अपि समयाभावात् केचन विषयाः अधिक तत्र वेगेन गताः, किन्तु केवलम् एतादृश वाङ्मयम् उपलभ्यते इति दर्शयितुम् अहं तत्र प्रयत्नं कृतवान्। एवं धन्यवादः महोदय। धन्यवादः महोदय। नमस्ते। सर्वे भवन्तु धन्यवादः महोदय। धन्यवादः। सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति शान्ति शान्तिः। नमस्ते, धन्यवादः। पुनर्मिलामः। धन्यवादः महोदय। धन्यवादः महोदय। बहु समीचीनं गुरुजी। धन्यवादः आचार्य। उत्तमरूपेण व्याख्यानं दत्तवान् महोदय। नमस्कारः, धन्यवादः।